गजेन्द्रैर्मणिगणखचितैः स्थापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी राशीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् मन्मन्दकटाक्षरब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा कुशो भाषमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं मङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात् वामं वाममद्य सवितः सवितरद्य वामं वाममद्य सवितः सवितरद्याद्य सवितर्वामं वामगो सवितरद्याद्य सवितर्वामं सवितर्वामं वामगो सवितः सवितर्वाममुगो वामगो सवितः सवितर्वाममो वाममुगो वामं वाममुष्वश्व उवामं वाममुष्वः पुष्प उभुष्वो दिवे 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 दिवेश्व उभुष्वो दिवे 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 दिवेश्वश्वो दिवे दिवे वामं वामं दिवे दिवेश्वश्वो दिवे दिवे वामं दिवे दिवे वामं वामं दिवे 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 वाममस्मभ्यमस्मभ्यं वामं दिवे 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 वाममस्मभ्यम् दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यं वामं वाममस्मभ्यगुं सावीः सावीरस्मभ्यं वामं वाममस्मभ्यगुं सावीः अस्मभ्यगुं सावीः सावीरस्मभ्यमस्मभ्यगुं सावीः अस्मभ्यमित्यस्माभ्यम् सावीरिति सावीः वामस्य वामस्य हि क्षयस्य हि वामस्य वामस्य हि क्षयस्य क्षयस्य हि क्षयस्य देव देव क्षयस्य हि क्षयस्य देव क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य देव भूरे देव भूरेर्भूरेर्देव देव भूरेरया भूरेर्देव देव भूरेरया भूरेर्भूरेरया धिया धियाया भूरेर्भूरेरया धिया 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 या धिया वामभाजो धिया या धिया वामभाजः वामभाजो धिया धिया वामभाजस्याम वामभाजो धिया धिया वामभाजस्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः श्यामेति श्याम नुकं विष्णोर्विष्णोर्नुकं वीर्याणि वीर्याणि नुकं विष्णोर्विष्णोर्नुकं वीर्याणि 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 नुकं वीर्याणि प्रवीर्याणि नुकं वीर्याणि वीर्याणि दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्थापिता हेमकुम्भैः
नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुराम् मन्मन्दकटाक्षरब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा कुशो भाषमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं मङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मीः प्रचोदयात् वामं वाममद्य सवितः सवितरद्य वामं वाममद्य सवितः सवितरद्याद्य सवितर्वामं वामगो सवितरद्याद्य सवितर्वामं सवितर्वामं वामगो सवितः सवितर्वाममुगो वामगो सवितः सवितर्वाममो वाममुगो वामं वाममुष्वश्व उवामं वाममुष्वः उभुष्वो दिवे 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 दिवेश्व उभुष्वो दिवे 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 दिवेश्वश्व दिवे दिवे वामं वामं दिवे दिवेश्वश्व दिवे दिवे वामं दिवे दिवे वामं वामं दिवे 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 वाममस्मभ्यमस्मभ्यं वामं दिवे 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 वाममस्मभ्यम् दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यं वामं वाममस्मभ्यगुं सावीरस्मभ्यं वामं वाममस्मभ्यगुं सावीः अस्मभ्यगुं सावीरस्मभ्यमस्मभ्यगुं सावीः अस्मभ्यमित्यस्माभ्यम् सावीरिति सावीः वामस्य वामस्य हि क्षयस्य हि वामस्य वामस्य हि क्षयस्य क्षयस्य हि क्षयस्य देव देव क्षयस्य हि क्षयस्य देव क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य देव भूरे देव भूरेर्भूरेर्देव देव भूरेरया भूरेर्देव देव भूरेरया भूरेर्भूरेरया धिया धियाया भूरेर्भूरेरया धिया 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 या धिया वामभाजो धिया या धिया वामभाजः वामभाजो धिया धिया वामभाजस्याम वामभाजो धिया धिया वामभाजस्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः श्यामेति श्याम नुकं विष्णोर्विष्णोर्नुकं वीर्याणि वीर्याणि नुकं विष्णोर्विष्णोर्नुकं वीर्याणि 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 नुकं वीर्याणि प्रप्रवीर्याणि नुकं वीर्याणि वीर्याणि प्रप्रवीर्याणि वीर्याणि प्रवोचं वोचं प्रवीर्याणि वीर्याणि प्रवोचं वोचं प्रप्रवोचं यो वोचं प्रप्रवोचं यः यो वोचं वोचं यः पार्थिवानि
पार्थिवानि यो वोचं वोचय्यः पार्थिवानि यः पार्थिवानि पार्थिवानि यो यः पार्थिवानि विममे विममे पार्थिवानि यो यः पार्थिवानि विममे पार्थिवानि विममे विममे पार्थिवानि पार्थिवानि विममे रजागुंसि रजागुंसि विममे पार्थिवानि पार्थिवानि विममे रजागुंसि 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 विममे विममे रजागुंसि यो यो रजागुंसि विममे विममे रजागुंसि यः मम इति ममे रजागुंसि यो यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायद यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थम् उत्तरगुं सधस्तगुं सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः सधस्थं विचक्रमाणो विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगायस्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगायस्त्रेधा त्रेधोरुगायो विष्णोर्विष्णोरुगायस्त्रेधा त्रेधोरुगायो विष्णोः उरुगायो विष्णोर्विष्णोरुगाय उरुगायो विष्णोरराटगुरराटं विष्णोरुगाय उरुगायो विष्णोरराटम् उरुगाय इत्युरुगायः रराटगुरराटं विष्णोर्विष्णोरराटमस्य शिरराटं विष्णोर्विष्णोरराटमसि रराटमस्य शिरराटगुं रराटमसि विष्णोर्विष्णोरसि रराटगुं रराटमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोः पृष्ठं पृष्ठं विष्णोरस्य सि विष्णोः पृष्ठं विष्णोः पृष्ठं पृष्ठं विष्णोर्विष्णोः पृष्ठमस्य सि पृष्ठं विष्णोः पृष्ठमसि पृष्ठमस्य सि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठं पृष्ठमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोष्ण्यत्रे श्न्यत्रे विष्णोरस्य सि विष्णोष्ण्यत्रे विष्णोष्ण्यत्रे श्न्यत्रे विष्णोर्विष्णोष्ण्यत्रे स्थस्थस्न्यत्रे विष्णोर्विष्णोष्ण्यत्रे स्थस्थस्न्यत्रे श्न्यत्रे स्थो विष्णोर्विष्णोस्थस्न्यत्रे श्न्यत्रे स्थो विष्णोः विष्णोर्विष्णोस्थस्थो विष्णो स्योर्विष्णोस्थस्थो विष्णो स्योः विष्णोर्विष्णोस्योरस्य स्योर्विष्णोर्विष्णोस्योरसि स्योरस्य स्योरसि विष्णोर्विष्णोरसि स्योरसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोर्ध्रुवं ध्रुवं विष्णोरस्य सि विष्णोर्ध्रुवं विष्णोर्ध्रुवं ध्रुवं विष्णोर्विष्णोर्ध्रुवमस्य सि ध्रुवं विष्णोर्विष्णोर्ध्रुवमसि ध्रुवमस्य सि ध्रुवं ध्रुवमसि वैष्णवं वैष्णवमसि ध्रुवं ध्रुवमसि वैष्णवं वैष्णवमस्य सि वैष्णवमस्य सि वैष्णवमस्य सि वैष्णवमसि वैष्णवमस्य सि वैष्णवं वैष्णवमसि विष्णवे विष्णवे
वैष्णवेसि वैष्णवं वैष्णवमसि विष्णवे विष्णवे विष्णवेस्यसि विष्णवे त्वा त्वा विष्णवेस्यसि विष्णवे त्वा विष्णवे विष्णवे त्वा कर्मणे कर्मणे वां देवेभ्यो देवेभ्यो वां कर्मणे कर्मणे वां देवेभ्यः देवेभ्यो देवेभ्यो वां देवेभ्यः सकेयगुं सकेयं देवेभ्यो वां देवेभ्यः सकेयं देवेभ्यः सकेयगुं सकेयं देवेभ्यो देवेभ्यः सकेयं वेशाय वेशाय सकेयं देवेभ्यो देवेभ्यः सकेयं वेशाय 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 सकेयगुं सकेयं वेशाय त्वा वेशाय सकेयगुं सकेयं वेशाय त्वा वेशाय वेशाय त्वा प्रत्युष्टं प्रत्युष्टं त्वा वेशाय वेशाय त्वा प्रत्युष्टा प्रत्युष्टं प्रत्युष्टं त्वा प्रत्युष्टगो रक्षो रक्षः प्रत्युष्टं त्वा प्रत्युष्टगुं रक्षः प्रत्युष्टगुं रक्षो रक्षः प्रत्युष्टं प्रत्युष्टगुं रक्षः प्रत्युष्टाः प्रत्युष्टा रक्षः प्रत्युष्टं प्रत्युष्टगुं रक्षः प्रत्युष्टाः प्रत्युष्टमिति प्रति उष्टम् रक्ष प्रत्युष्टा प्रत्युष्टा रक्षो रक्ष प्रत्युष्टा अरातयो रातयः प्रत्युष्टा रक्षो रक्ष प्रत्युष्टा अरातयः प्रत्युष्टा अरातयो रातयः प्रत्युष्टा प्रत्युष्टा अरातयो धूर्धूररातयः प्रत्युष्टा प्रत्युष्टा अरातयो प्रत्युष्टा इति प्रति उष्टाः धोरस्य धोरसि धोर्बधोर्वासि धोरसि धोर्वधोर्वास्यसि धोर्वधोर्वन्तन् धोर्वन्तन् धोर्वास्यसि धोर्वधोर्वन्तन् धोर्बधोर्वन्तन् धोर्वन्तन् धोर्बधोर्बधोर्वन्तन् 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 धोर्वन्तन् धोर्वधोर्वधोर्वन्तन् धोर्वन्तन् धोर्वतन्तन् धोर्वधोर्वन्तन् धोर्वन्तन् धोर्वतन्तन् धोर्वधोर्वतयो यस्तन् धोर्वधोर्वतयः तयो यस्तन्तयोस्मानस्मान् योऽस्मानस्मान् यो योऽस्मान् धोर्वति धोर्वत्यस्मान् यो योऽस्मान् धोर्वति धोर्वत्यस्मानस्मान् धोर्वति तन्तन् धोर्वत्यस्मानस्मान् धोर्वति तन्तन् धोर्वति धोर्वति तन्धोर्वधोर्वतन् धोर्वति धोर्वति तन्धोर्वा धोर्वधोर्वदन्तन् धोर्वयं धोर्वदन्तन् धोर्वयं धोर्वयं वयं वयं धोर्वधोर्वयं वयं वयं धोर्वामो धोर्वामो वयं धोर्वामः धोर्वामो वयं धोर्वामस्त्वं धोर्वामो वयं धोर्वामस्त्वं धोर्वामस्त्वं धोर्वामो धोर्वामस्त्वं देवानां त्वं धोर्वामो धोर्वामस्त्वं देवानां त्वं देवानामस्यसि देवानां त्वं देवानामसि चक्षुषा प्रेक्षेमाभिर्मा संविद्धामात्वा हि गुंसि अधिप एव दैवतन्नः वृषभाद्रीश्वर एव दैवतन्नः
फणिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्री श्रीनिवासः परदैवतन्नः श्री श्रीनिवासः परबन्धनन्नः श्री श्रीनिवासः कुलदैवतन्नः श्री श्रीनिवासः परमगतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदय सरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मी।